अनुषंग विषये उच्यते। बहवः शेषापेक्षिणः वर्तन्ते। बहवः शेषापेक्षिणः वर्तन्ते। तत्र एकस्य शेषिणः अनन्तरं शेषसमाम्नातः याते अग्ने अयाशया तनुर्वर्षिष्ठागक्वरेष्ठोग्रं वचो अपावधीन त्वेषं वचो अपावधि स्वाहा याते अग्ने रजाशया हराशया इति अस्ति। तत्र अयाशया रजाशया हराशया इति त्रयः मन्त्राः। तत्र रजाशया हराशया इति मन्त्रयोः शेषापेक्षा वर्तते। रजाशया हराशया इत्युक्ते अनन्तरं किम्? रजाशया तनोर्वर्षिष्ठागक्वरेष्ठोग्रं वचो अपावधि स्वाहा हराशया इत्यत्रापि तनोर्वर्षिष्ठा इति योजनीयम्। तत् प्रथमे अयाशया इत्यस्ति किल, तत्र तावत् शेषस्य कथनं वर्तते। तत्र शेषकथनं वर्तते। तत्र उत्तरयोः शेषापेक्षिणोः अयमेव शेषः अनुषज्यते, न तु लौकिकः अध्याह्रियते अकृतत्वात्। याते अग्ने रजाशया इत्यस्ति, अर्थपूर्तिः नास्ति, आकांक्षा वर्तते। किं कर्तव्यम्? इदमेव तत्र योजनीयम्। अनुषङ्गकार्यः अस्य कुतः कृतं वाक्यं तनूर्वर्षिष्ठा इति यद् वर्तते तस्य अनुषङ्गः कर्तुं शक्यते। किमर्थं लौकिकवाक्यम् अकृतं कर्तव्यम्? लौकिकवाक्यम् अकृतं क्रियते चेत् कः क्लेशः चेत् तत्र स्वकीयं वाक्यं किल, एकैकः एकैकविधया तत्र अनुषङ्गं कुर्यात् एवं किल। तत्र विवाहः क्रियते, विवाहः कार्यते, विवाहप्रक्रिया काचिदस्ति, विवाहनियमाः वर्तन्ते। तान् नियमान् आश्रित्य पृथुग्मन्ताधियसानस्ति इति वाक्येन तत्र सर्वे तत्र किं भवति जागवासमिति तत्र कुर्वन्ति भवतु। परन्तु चतुर्थानां विवाहे प्रक्रिया कापि नास्ति। तत्र एकः गत्वा वनमाली गदीशाङ्गी इति वाक्यम् उक्त्वा विवाहं कारयति, अन्यमन्त्रम् उक्त्वा अन्यश्लोकम् उक्त्वा कारयति। कोऽपि नियमः नास्ति। लौकिकवाक्येन यदि कर्तव्यं भवति, लौकिकवाक्येन यदि कर्तव्यः भवति विवाहादि तर्हि व्यवस्था न स्यात् इति। न चासौ एकत्र निबद्धः अन्यत्र नेतुम् अशक्यः सर्वार्थत्वेन आम्नानात्। तत्र पूर्वपक्षी पृच्छति, याते अग्नेयाशया तनूर्वर्षिष्ठा इत्यस्ति, रजाशया हराशया इत्यत्र नास्ति। अतः एकत्र उक्तः अन्यत्र नेतुं न शक्यते चेत् सर्वार्थत्वेन तनूर्वर्षिष्ठा इति आम्नादमिति कृत्वा अन्यार्थत्वेन नेतुं शक्यते। आकांक्षा योग्यतयोः अविशिष्टत्वात् अयाशया इत्यस्य तनूर्वर्षिष्ठा इत्यस्य च या आकांक्षा या च योग्यता वर्तते ते अनयोरपि वर्तेते। आकांक्षा योग्यते ते अनयोरपि रजाशया हराशया इति स्थलेपि वर्तेते। तत्र आसक्तिरस्ति वा? असम्बन्धिपदेन अव्यवधानम् आसक्तिः।
तत्र असम्बन्धिपदेन अव्यवधानं नास्ति। तत्र अस्माकं वेदे याते अग्ने याशया रजाशया हराशया तमोर्वशिष्ठ इत्येवस्ति। अत्र तु कथं वदति अयम् अयाशया तमोर्वशिष्ठा इत्यस्ति। रजाशया हराशया इत्यनयोः उपरि तमोर्वशिष्ठा इति नास्ति, तस्य अनुषङ्गकार्यः इति वदति। तत् किं भवति, आनुपूर्वी भेदः अस्ति चेदपि विवक्षानुरोधेन आकांक्षा विद्यते। रामः ग्रामं प्रति गच्छति, रामो गच्छति ग्रामम् इति वदति गमनिताम्। अस्माभिः तत्र योजना क्रियते किल, रामः ग्रामं गच्छति इति अस्माभिः योजना क्रियते किल। योजना तु दूषण अनर्हा। याते अग्ने अयाशया रजाशया हराशया इति अस्ति, अस्तु, परन्तु तनूर्वशिष्ठा इति तु अयाशया इत्यत्र अन्वेति। मध्ये वर्तमानयोरपि तनूर्वशिष्ठा इत्यनेन योग्यता आकांक्षा च वर्तते। सन्निधानमपि असम्बन्धिपदव्यवधानरूपम् अस्ति। न हि आनन्तर्यमेव सम्बन्धकारणम्। तत्र वदति आनन्तर्यम् यत्र अस्ति तत्रैव शाब्दबोधः इति न। असम्बन्धिपदव्यवधानाभावे शाब्दबोधः आनुभविकः। आनन्तर्यम् अस्ति चेदेव शाब्दबोधः भवति इति न। असम्बन्धिना पदे तत्र पश्यतु, अयाशया रजाशया हराशया तनूर्वशिष्ठा इत्यस्ति। तन्मध्ये असम्बन्धि किं पदमस्ति? किं पदं नास्ति। सर्वेषां समानं तनूर्वशिष्ठा इति तु सर्वेषां समानम्। अतः असम्बन्धिपदव्यवधानाभावे शाब्दबोधः अनुभविकः वर्तते। तत्र एकं पद्यमस्ति न्यायभाष्योदाहरणम्। यस्य येनार्थसम्बन्धः दूरस्थस्यापि तस्य सः अर्थतो ह्यर्थानाम् आनन्तर्यम् अकारणम्। यस्य येन अर्थसम्बन्धः दूरस्थस्यापि यस्य येन अर्थसम्बन्धः वर्तते तदन्वयः भवति। अर्थतो हि असमर्थानां सामर्थ्यं विना वह्निः गृहम् वह्निः भुक्तम् इति प्रयोगः क्रियते मन्यता। उभयोः आनन्तर्यमस्ति, सामर्थ्यं नास्ति किल। वह्निः शुक्लः देवदत्तेन भुक्तम् इत्युक्तौ भवति। वह्निर्भुक्तम् इत्युक्तौ आनन्तर्यमात्रेण शाब्दबोधः न भविष्यति। सर्वाव्यवधानस्य सकृत्पाठेऽपि अशक्यतया सकृत्पाठः क्रियते मन्यताम्। तत्रापि सर्वाव्यवधानं न भवति। अयाशया रजाशया हराशया इति सकृत्पाठः क्रियते, तत्रापि सर्व अव्यवधानं भवति वा? अयाशया इत्यनन्तरम् आशयाद्वयं वर्तते वा न? अतः असम्बन्धिपदव्यवधानमेव वक्तव्यं। तदस्ति अत्र। आकाङ्क्षात्रयेणैव च सर्वार्थत्वज्ञान उपपत्तेः आवृत्तपाठस्य सर्वान्तपाठस्य च आपादयितुम् अशक्यत्वात्। आवृत्तिः वक्तुं न शक्यते, सर्वान्तपाठोऽपि वक्तुं न शक्यते। अपेक्षितदेशपाठः लिङ्गेनैव ज्ञातुं शक्यते इति अनुषङ्ग एव। पश्यतु, अत्र प्रश्नः क्रियते, आवृत्तिः क्रियताम् इति चेत् भोः असम्बन्धिपदव्यवधानमस्ति। आकाङ्क्षादित्रयेणैव आकाङ्क्षा योग्यता सन्निधिभिः सर्वेषां तनूर्वशिष्ठा इत्यत्र अन्वयः भवितुमर्हति। तनूर्वशिष्ठा इत्यस्य सर्वान्ते पाठः भवतु इति प्रश्नः। याते अग्ने याशया तनूर्वशिष्ठा अग्रं वचो
अपावधि स्वाहा याते अग्नेरयाचया याते अग्ने हराशया इति पाठः तेन गृहीतः। तर्हि एवं मास्तु तरुणवरिष्ठा इत्यस्य सर्वान्ते स्थापनं भवतु इति चेत् तत्कथं कर्तुं शक्यते? सर्वान्तपाठः कथम् आपादयितुं शक्यते? शास्त्रेण नैव वक्तव्यम्। अतः अपेक्षितदेशपाठः लिङ्गेनैव ज्ञातुं शक्यते। तरुणवरिष्ठा वरिष्ठोग्रं वचः इति आयाशया इत्यनन्तरं वर्तते, रजाशया हराशया इत्यनन्तरं नास्ति तत्। तर्हि तत्रापि अयं पाठः अपेक्षितः इति लिङ्गेनैव ज्ञातुं शक्यते। अतः आम्नानं तनूर्वरिष्ठा इति आम्नानं सर्वार्थम् इति ज्ञायते चेत् अनुषङ्गः कर्तव्यः। अनुषङ्गाधिकरणे इदानीं क्रियते। इदानीं किमुक्तम्? यत्र बहवः शेषापेक्षिणः सन्ति, विचारितम्। इदानीं यत्र शेषिणः तावत् निराकाङ्क्षाः वर्तन्ते, अन्ते एकः शेषः साकाङ्क्षः उक्तः, तत्र विचारः क्रियते। निराकाङ्क्षाः शेषिणः, एकः शेषः उक्तः वर्तते, निराकाङ्क्षः सापेक्षः, तत्र उच्यते चित्पतिस्त्वा पुनातु वाक्पतिस्त्वा पुनातु देवस्त्वा सविता पुनातु इति वाक्यानि सन्ति। अत्र पुनातु इति क्रियापदान्तं वाक्यत्रयम्, तेन वाक्यत्रयेण तत्र निराकाङ्क्षबोधः जातः। शेषिणां त्रयाणां तु आकाङ्क्षा नास्ति, परन्तु यदनन्तरम् अच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः इति वाक्यं वर्तते, परन्तु अच्छिद्रेण पवित्रेण इति वाक्यं शेष्यपेक्षं वर्तते। तत्र किं कर्तव्यं चेत् तत्रापि सन्निधियोग्यत्वयोः अनुशेषात् अनुषङ्गः चित्पतिस्त्वा पुनातु अच्छिद्रेण पवित्रेण वाक्पतिस्त्वा पुनातु अच्छिद्रेण पवित्रेण इति तत्र अनुषङ्गः कार्यः। सन्निधिः नाम आसक्तिः, योग्यता नाम अर्थ अबाधः, अर्थ अबाधस्य आसक्तेश्च अविशिष्टत्वात्। यथा याते अग्नेयाशया रजाशया हराशया इत्यत्र शेषापेक्षिणां बहूनां आद्यस्य अनन्तरं शेषसमाम्नायते इत्युक्तम्। याते अग्ने अयाशया तनोर्वरिष्ठागत्वरेठो ब्रह्मचः इत्यस्ति। प्रजाशया हराशया इत्यपि वर्तते। एतेषां त्रयाणां मध्ये प्रथमस्य अनन्तरं शेषः कथितः वर्तते, अन्ययोः द्वयोः अनन्तरं शेषः न कथितः, तत्र अनुषङ्गः उक्तः। तथा यत्र तावत् निराकाङ्क्षा एव शेषिणः चित्पतिस्त्वा पुनातु वाक्पतिस्त्वा पुनातु देवस्त्वा सविता पुनातु इत्यत्र आकाङ्क्षा कापि नास्ति, परन्तु अच्छिद्रेण पवित्रेण इति अनन्तरं पठ्यमानस्य वेदवाक्यस्य आकाङ्क्षा वर्तते। अत्रापि अनुषङ्गः कर्तव्यः। अच्छिद्रेण पवित्रेण इति तावत् चित्पतिस्त्वा पुनातु अच्छिद्रेण पवित्रेण वाक्पतिस्त्वा पुनातु अच्छिद्रेण पवित्रेण इति वक्तव्यम् इति। तत्र कश्चित् प्रश्नः क्रियते, अनुषङ्गः प्रकृते शेषिणाम् आकाङ्क्षया न भवति। शेषिणाम्
आकांक्षया अत्र अनुषङ्गः नास्ति। कुतः? चित्पतिस्त्वापुनातु इति वाक्यं तु स्वार्थबोधे परिसमाप्तम्। तस्य वाक्यस्य कापि आकांक्षा नास्ति। परन्तु अच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः इति वाक्यस्य आकांक्षा वर्तते इति कृत्वा अन्वयो वक्तव्यः। ज्ञातं वा न वा? इदम् अत्र स्वारस्यम्। इयम् उत्थाप्याकांक्षा। उत्थाप्याकांक्षा नाम अच्छिद्रेण पवित्रेण इति वाक्यमस्ति। तद्वाक्यं मम कुत्र अन्वयः इति पृच्छति। अस्य अन्वयः वक्तव्यः इति कृत्वा अस्य अन्वय आकांक्षा वर्तते इति कृत्वा शेषिणी आकांक्षा उत्थाप्यते। ज्ञायते वा? अस्माकं गृहे अद्य पाकः न क्रियते इति निर्णयः कृतः। दम्पती स्तः। अद्य पाकः मास्तु, भाभ्यां मन्दिरं गम्यते, तत्र कोऽपि प्रसादः लभ्यते इति चिन्त्यते। परन्तु कश्चित् आगच्छति अतिथिः। सा वदति, इदानीं मह्यं पाकं कृत्वा मह्यं पाकं विधाय देहि इति वदति। तर्हि किं कर्तव्यम्? पाककरणे आकांक्षा अनेन उत्थाप्य एवं किल ताभ्यां दम्पतीभ्यां पाककरणे आकांक्षा नास्ति, सा आकांक्षा इदानीम् उत्थापिता। परन्तु अत्र प्रश्नः वर्तते, चित्पतिस्त्वापुनातु वाक्पतिस्त्वापुनातु देवस्त्वा सविता पुनातु इत्यस्ति। अनन्तरम् अच्छिद्रेण इत्यस्ति। तस्य सापेक्षता अस्ति। तदर्थम् एतेषु त्रिषु वाक्येषु एकत्रैव आकांक्षा उच्यते। कुत्रचित् अन्वयो वक्तव्यः। कुत्रचित् अन्वयो वक्तव्यश्चेत् एकत्रैव अन्वयः उच्यताम्। न च उत्थाप्य आकांक्षाया एकसम्बन्धेनैव चरितार्थत्वात् आनन्तर्यस्य नियामकत्व उपत्तिः। आनन्तर्यम् सन्निधिः आसक्तिः नियामिका भवति। तर्हि किम् आयाति? चित्पतिस्त्वापुनातु वाक्पतिस्त्वापुनातु देवस्त्वा सविता पुनातु अच्छिद्रेण पवित्रेण। अच्छिद्रेण पवित्रेण इत्यत्र आसक्तिरस्ति। देवस्त्वा सविता पुनातु इत्यस्य आसक्तिरस्ति। एकत्रैव अन्वयः भवतु। श्रूयतां वा? श्रूयताम्। एकत्रैव अन्वयः अपेक्षितः। अच्छिद्रेण पवित्रेण इत्यत्र अन्वयाकांक्षा वर्तते। त्रिषु वाक्येषु किमर्थम् अन्वयः उच्यते? त्रिषु वाक्येषु अन्वयः मास्तु। तत्र वदति त्रिषु वाक्येषु अन्वयः नास्ति चेत् विनिगमना विरहात् कस्मिन् वाक्ये अन्वयः उच्यते? विनिगमना विरहात् सिद्धं चेत् सर्वत्र सिद्धमेव। विनिगम एवं वदन्ति लोकन्यायः। विनिगमना विरहात् सिद्धं चेत् सर्वत्र भवति। विनिगमना एकतरपक्षपातिनी युक्तिः विनिगमना। अन्यतरपक्षपातिनी अथवा अन्यतम प्रकृति अन्यतम पक्षपातिनी युक्तिः नास्ति। चित्पतिस्त्वापुनातु इत्यत्र अन्वेति वा, वाक्पतिस्त्वापुनातु इत्यत्र अन्वेति वा, देवस्त्वा सविता पुनातु इत्यत्र अन्वेति वा इति विनिगमना विरहात् सर्वत्रैव अन्वयः इति वक्तव्यम्। सर्वत्रैव अन्वयः इति वक्तव्यम्। तत्र समाधत्ते देवस्त्वा सविता पुनातु इत्यस्ति किल, तत्र सान्निध्यम् अधिकम्। देवस्त्वा सविता पुनातु अच्छिद्रेण पवित्रेण सान्निध्यम् तदेव विनिगमकम् इति वदति। तत्र वदति समाधानम्, शेषाकांक्षया आकांक्षा उत्थापनेऽपि
प्रधानत्वात् शेषिणां विनिगमना विरहेण सर्वेषामेव शेषग्राहकत्वावगतेः आनन्तर्यस्य अनियामकत्वात् पश्यतु शेषस्य आकांक्षा वर्तते शेषस्य अच्छित्रेण पवित्रेणेति वाक्यस्य आकांक्षा भवति तया आकांक्षया शेषिणः आकांक्षा उत्थाप्यते एवं उत्थाप्यते इति स्वीक्रियते चेदपि तत्र उत्थापनं क्रियते तर्हि पूर्वपक्षिणा पृष्टम् एकत्रैव उत्थापनं क्रियताम् त्रिषु वाक्येषु किमर्थम् उत्थापनं क्रियते आकांक्षायाः उत्थापनं त्रिषु वाक्येषु किमर्थं कर्तव्यम् एकत्रैव भवतु इति तत्र वदति शेषस्य आकांक्षया शेषिणी आकांक्षा उत्थाप्यते तत्र विनिगमना विरहात् सर्वेषां प्रधानानामेव शेषग्राहकत्वं स्वीक्रियते न सर्वेषामेव प्रधानभूतानां वाक्यानां शेषग्राहकत्वं स्वीक्रियते आनन्तर्यम् अस्ति किल चेत् आनन्तर्य अनियामकम् आनन्तर्यस्य अयमाशयः अनियमे सति आनन्तर्यं नियामकम् इति पूर्वमुक्तम् अनियमे सति आनन्तर्यं नियामकम् इति पूर्वमुक्तम् इदानीं किं वदति आनन्तर्यं प्रथमतः न प्राप्तमेव इति वदति प्रथमतः आनन्तर्यं प्राप्तं चेत् तस्य नियामकत्वं भवति तत्रान्वयः अत्रान्वयो अत्रान्वयो वा इति आनन्तर्यमेव इदानीं न प्राप्तं कुतः इति चेत् शेषस्य आकांक्षा वर्तते अच्छिद्रेण पवित्रेण इत्यस्ति अच्छिद्रेण पवित्रेण किं कर्तव्यम् पुनातु नाम पावनं कार्यम् तर्हि पावनं कार्यम् इति अर्थतः वाक्यस्य आकांक्षा हि अर्थद्वारा भवति अच्छित्रेण पवित्रेण किं कर्तव्यम् इति चेत् पुनातु इति भवति पुनातु इति स्थलत्रयेपि वर्तते अतः पुनातु पदघटितवाक्येषु त्रिषु अपि आकांक्षायाम् उत्थापितायां सति अनन्तरं भवान् आनन्तर्यं चिन्तयति त्रिषु वाक्येषु पुनातु इति पदमस्ति अर्थद्वारा आकांक्षा सम्भवः जातः तदनन्तरं त्रिष्वपि पुनातु त्रयमस्ति त्रिष्वपि अस्य अन्वययोग्यता अस्ति परन्तु देवस्त्वा सविता पुनातु इति वाक्यस्यैव आनन्तर्यं वर्तते इति सः चिन्तयति तच्चिन्तनं कदा भवति आकांक्षा अनन्तरं भवति एकः शिष्यः वर्तते त्रयाणां सविधे पठितुं सः पृच्छति एते त्रयः अपि पाठयितुं नेच्छन्ति आवश्यकता नास्ति परन्तु अयम् इच्छति इति कृत्वा त्रयः अपि पाठयितुं सन्नद्धाः तत्र अयं किं करोति पार्श्वगृहे अयमस्ति अतः अस्य विधेये पठामि इति वदति चेत् अयुक्तं भवति यतः प्रथमतः तेषु त्रिषु विद्वत्सु आकांक्षा उत्थापिता उत्थापनानन्तरम् आनन्तर्यम् अत्र अस्ति इत्युक्तौ अयुक्तं किल ततः पूर्वं चिन्तनीयमस्ति अहं पार्श्वगृहे वर्तमानसविधेये पठामि ते दूरे सन्ति इति पूर्वं चिन्तनीयमस्ति तथा च अत्र
आनन्तर्यापेक्षया योग्यतायाः प्राबल्यम् उच्यते वा? योग्यतायाः नाम योग्यतायाः प्राबल्यम् इति नास्ति। विषयः भवति तत्र अर्थद्वारा अन्वयः उच्यते। अर्थद्वारा अन्वयकथनकाले प्रथमतः त्रिष्वपि वाक्येषु पावन प्रतिपादनात् पुनातु इति पावन प्रतिपादनात् तत्र योग्यता तत्र आकांक्षा उत्थापिता। आकांक्षा उत्थापनानन्तरं सन्निधिः नियामकः न भवति। परन्तु अत्र योग्यता सन्निधि अपेक्षया प्रबला इति तु नोच्यते। योग्यता सन्निधिश्च सर्वत्रैव भाषान्तरे सप्लिमेण्टरी इति उच्यते किल। योग्यतायाः कृते आकांक्षा तावत् सर्वदा आकांक्षा आसक्तिश्च सर्वदा सहकारिण्यौ भवतः विरोधः कदापि न भवति। अत एव अनेक हविष्क कृति सन्निधि पठित उपहोमानां सर्वार्थत्वमेव इति। अनेक हविष्क विकृति सन्निधौ उपहोमाः इति केचित् सन्ति। उपहोमाः आमनस्यामनस्ये वा इति तिस्राहुतिर्जुहोति अस्ति किल। तत्र उपहोमाः केचित् पठिताः। उपहोमाः पठिताः अनन्तरम् अन्येपि उपहोमाः पठिताः सन्ति। कुत्र प्रसिद्ध उपहोमाः सन्ति। सोऽत्र जुहोति इति अस्ति किल। तत्र अग्नये स्वाहा, कृत्तिकाभ्य स्वाहा, अम्बायै स्वाहा, तुलायै स्वाहा, अनितत्ते स्वाहा, भुजन्ते स्वाहा, मेघयन्ते स्वाहा, वर्षयन्ते स्वाहा, चुग्निगाय स्वाहेति अस्ति। तत्र उपहोमाः इत्युच्यन्ते। एते उपहोमाः इति केचित् होमाः। एते होमाः विकृतिसन्निधौ पठ्यन्ते। विकृतिसन्निधौ पठ्यमानाः एते उपहोमाः विकृतौ अन्यतराकांक्षया अन्वीयन्ते। सम्यक् पश्यन्तु। प्रकृतिवत् विकृतिः कर्तव्या इति न्यायः। प्रकृतौ यानि अङ्गानि भवन्ति तानि अङ्गानि विकृतौ अतिदेशात् प्राप्नुवन्ति। अतिदेशात् प्राप्नुवन्ति यानि अङ्गानि, अतिदेशात् प्राप्नुवन्ति यानि अङ्गानि तानि अङ्गानि विकृतेः आकांक्षया प्राप्नुवन्ति। अङ्गानाम् आकांक्षा नास्ति। अङ्गानाम् आकांक्षा नास्ति। एतानि अङ्गानि प्रकृतौ चरितार्थानि। एतानि अङ्गानि उपकारकरत्वेन प्रकृतौ चरितार्थानि। इतः परं मया किं कुत्र उपकर्तव्यम् इति तद् चिन्ता नास्ति। अङ्गानां तथा किल। लोकेऽपि कश्चित् जनः अस्ति मया कस्य उपकारः कर्तव्यः इति पृच्छति। उपकारः क्रियते। कश्चित् आह्वयति मम गृहे पाकं कुरु, तत्र ब्राह्मणानां परिवेषणं कुरु इति वदति, करोति। तेन सन्तोषः जायते, मम उपकार्यं किञ्चित् लब्धम् इति। परन्तु ततः परं तस्मिन् गृहे भवान् सम्यक् पाकादिकं कृतवान्, परिवेषणादिकं कृतवान् इति मया ज्ञातम्। तद्वत् मम गृहे कुरु इति वदति कश्चित्। अस्य आकांक्षा नास्ति। तस्य आकांक्षया अयं प्रविशति तत्र। एवं किल। तद्वत् प्रकृतेऽपि प्राकृतानि अङ्गानि विकृतौ आगच्छन्ति। विकृतेः आकांक्षा अस्ति। यतः विकृतिसन्निधौ अङ्गानि न पठितानि। विकृतिसन्निधौ अङ्गानि न पठितानि इति कृत्वा प्रकृतिवत् विकृतिः कर्तव्या इति अधिदेशेन आगतानि प्राकृताङ्गानि स्वीक्रियन्ते। तर्हि अन्यतराकांक्षा तत्र विकृतेः आकांक्षा। प्रकृते
विकृतेराकांक्षा अंगानाम् आकांक्षा नास्ति परन्तु उपहोमाः सन्ति किल उपहोमाः विकृतिसन्निधौ पठिताः तेषाम् आकांक्षा वर्तते विकृतेः आकांक्षा नास्ति कुतः विकृतिः पृच्छति मम इति कर्तव्यता का कथं कुर्याम् कथं भावयेत् इति आकांक्षा वर्तते प्राकृतांग प्रकृतिवत् विकृतिः कर्तव्या आग्नेयवत् शौर्ययागं कुर्यात् आग्नेयवत् इति अधिदेशवाक्येन आग्नेय अंगानि सर्वाण्यपि शौर्य आगच्छन्ति विकृतित्व शान्ताकांक्षा परन्तु विकृतिसन्निधौ पठिता उपहोमाः सन्ति तेषाम् आकांक्षा वर्तते मम उपकार्यं किम् भवति किल तत्र अनेक हविष्क विकृतिसन्निधौ पठिता उपहोमाः ते उपहोमाः सर्वेषु हविषु अङ्गानि भवन्ति यदि बहूनि हवीगुंषि उक्तानि अन्तिम हविस्सन्निधौ पठितः उपहोमः अन्तिम हविषः एव अङ्गमिति न ज्ञातं वा यतः उपहोमानां भवति प्रधानाकांक्षा वर्तते उपहोमानां तावत् प्रधानाकांक्षा वर्तते प्रधानेषु हविषु तत्र आकांक्षा उत्थापिता वर्तते उत्थापितायां सत्यां न पार्श्वे वर्तते इति कृत्वा अस्यैव हविषः उपहोमः अङ्गम् इति वक्तुं न शक्यते ज्ञातं वा अत्र प्रतिप्रधानं गुणावृत्तिन्यायः प्रतिप्रधानं गुणावृत्तिन्यायः वदति अतश्च मुख नाभिगुल्फ प्रदेश पावनार्थेषु एतेषु मंत्रेषु मुखम नाभि गुल्फ गुल्फनं मुख्य प्रदेश एतेषु प्रदेशेषु पावनार्थं एते मंत्राः पठिताः एतेषु मंत्रेषु शेषः अनुषज्यते प्रतिप्रधानावृत्ति न्यायात् प्रतिप्रधानं गुणावृत्ति न्याय ज्ञायते वा शेषः अनुषज्यते प्रतिप्रधानावृत्ति न्यायात् प्रतिप्रधानं गुणावृत्ति न्यायः इदानीं पश्यन्तु तत्र गृहे वेदपारायणं कुर्वन्ति पञ्चशः आगत्य वेदपारायणं कुर्वन्ति वेदपारायणं कुर्वन्तः ते ऋत्विजः ब्राह्मणाः तेषां कृते दक्षिणादानं क्रियते दक्षिणादानं कान् उद्दिश्य क्रियते ब्राह्मणान् उद्दिश्य क्रियते कथं क्रियते अस्माभिः एकैकस्य सविधे गत्वा दक्षिणा दीयते प्रति व्यक्ति दक्षिणा भिद्यते प्रतिप्रधानं गुणावर्ति न्यायः भवन्तः सर्वेपि वेदपारायणं कृतवन्तः स्वीकुर्वन्तु 500 रूप्यकाणि इत्युक्तौ तेन स्वीकुर्वन्तु प्रतिप्रधानं गुणावर्ति न्याय एकैकसविधे दातव्यम् प्रतिप्रधानं गुणावर्ति न्याय अस्य बहु अस्य न्यायस्य उदाहरणानि बहूनि सन्ति अस्य न्यायस्य उदाहरणं बहु वर्तते तत्र वैदिककार्येषु बहु परन्तु व्रीहिं प्रोक्षति तत्र नास्ति व्रीहिं प्रोक्षणं तु गुणः व्रीहयः प्रधानभूताः प्रतिव्रीहि प्रोक्षणं नास्ति केनापि तथा न क्रियते तत्र तदर्थम् एकम् अधिकरणमस्ति तस्य व्रीहिं प्रोक्षति तत्र अपवादः अन्यत्र तथा वर्तते प्रतिप्रधानं गुणावर्ति अतः शेषः तावत् अच्छिद्रेण पवित्रेण इति अयं मन्त्रः प्रतिप्रधानम् अन्वयति इति सिद्धान्तः